उभयत्र न वस्तुतो ज्ञातृत्वमस्ति। अहंकारस्तु अनुभूतेः अभिव्यञ्जकः स्वात्मस्थानेव अनुभूति अभिव्यनक्ति आदृशादिवत् इति तत्र उक्तम्। अनुभूतौ अपि ज्ञातृत्वं नास्ति, अंतःकरणे अपि ज्ञातृत्वं नास्ति। ज्ञातृत्वं तावत् अंतःकरणे वर्तते, अनुभूतौ आरोप्यते इति कश्चित् पक्षः खण्डितः। अनुभूतौ अपि वस्तुतः ज्ञातृत्वं नास्ति, अंतःकरणेपि ज्ञातृत्वं नास्ति, परन्तु अहंकारः अनुभूतिम् अभिव्यञ्जयति। अभिव्यञ्जकः अयम् अहंकारः अनुभूतिम् स्वात्मस्थान् अभिव्यञ्जयति आदर्शादिवत्। मुखस्य अभिव्यञ्जकः आदर्शः स्वात्मस्थम् मुखम् अभिव्यञ्जयति। मणिः कमपि पदार्थम् अभिव्यञ्जयति स्वात्मस्थम् अभिव्यञ्जयति। कृपाणः तथैव करोति। कृपाणः नाम किञ्चित् खड्गविशेषः, तत्र अत्यन्तम् पालपल्लीयुक्तः कृपाणः स्वात्मस्थमेव पदार्थम् अभिव्यनक्ति। तद्वत् ज्ञातृत्वम् अनुभूतौ अपि नास्ति, अहङ्कारेऽपि नास्ति, परन्तु अनुभूतिम् अहङ्कारः स्ववृत्तित्वेन अभिव्यनक्ति। तेन किम् आयाति? अहङ्कारः अनुभूत्याश्रयः इति प्रत्ययः भवति, तद् खण्डयति यमुनाचार्याणां ग्रन्थमाश्रित्य। आत्मा स्वप्रकाशः, स्वप्रकाशा इयम् अनुभूतिः जडेन अहङ्कारेण अभिव्यज्यते इति कथनम् अयुक्तम्। इदं स्वारस्यम्। भवता एवम् उच्यते स्वप्रकाशत्वम् अनन्याधीनप्रकाशत्वम् इति। अनन्याधीनप्रकाशत्वे स्वीकृतेऽपि अन्येन प्रकाशते इति कथनम् अयुक्तम्। अस्मन्मतरीत्या स्वप्रकाशस्यापि वस्तुनः अन्यप्रकाश्यत्वम् यदि स्वीक्रियते तदानीमपि इदमयुक्तम्। भवन्मतरीत्या अन्यप्रकाश्यत्वमेव नास्ति, अस्मन्मतरीत्या ज्ञानस्य अन्यप्रकाश्यत्वम् स्वीक्रियते। स्थानोपादानादिलिङ्गैः परज्ञानस्यापि अन्वेयत्वादिति पूर्वमुक्तम्। स्वस्यापि अतीतज्ञानस्य अज्ञासितमिति अनुभववेद्यत्वम् उक्तम्। तथापि जडेन अजडस्य प्रकाशः इति अयुक्तम्। परगतज्ञानम् मदीयज्ञानेन विषयीक्रियते इति चेत् मम ज्ञानमपि स्वप्रकाशम्, परगतज्ञानमपि स्वप्रकाशम्। स्वप्रकाशेन ज्ञानान्तरेण मम अतीतं ज्ञानम् अन्यस्य अतीतं ज्ञानं वा स्वस्य अतीतम् अन्यस्य ज्ञानं वा स्वस्य अतीतं ज्ञानं वा प्रकाश्यते इति कथने युक्तिः वर्तते। जडेन अहङ्कारेण स्वप्रकाशरूप अनुभूति अभिव्यज्यते इति अयुक्तम्। तत्र आचार्य श्रीसूक्तिः शान्ताहङ्कार इव आदित्यम्। शान्तः अङ्गारः, आदित्यम् अभिव्यनक्ति इति चेत् भवान् स्वीकरोति वा? शान्तः अङ्गारः आदित्यम् अभिव्यनक्ति इत्युक्तौ यथा वा अयुक्ततः? तद्वत् स्वयं ज्योतिषम् आत्मानम् व्यनक्ति इति न युक्तिमत्। शान्ताङ्गारः आदित्यम् इव
जड़ात्मक अहंकार स्वयं ज्योतिषम आत्मान अभिव्यक्ति अभिव्यनक्ति इति कथनम न युक्तिमत् तदेव आचार्य उपादयन्ति स्वयं प्रकाश अनुभवाधीन सिद्धयो हि सर्वा सर्वे पदार्था स्वयं प्रकाश रूपा अनुभूति तया अनुभूत्या सर्वे पदार्थाः सिद्ध्यन्ति येन सर्वे पदार्थाः सिद्ध्यन्ति तैः पदार्थैः अयम् स्वप्रकाशः पदार्थः अनुभू प्रकाश्यते इति अयुक्तम् तत्र तदायुक्त प्रकाशः अनुभूत्यायुक्त प्रकाशः अचिद अहंकारः अनुदित अनस्तिमित स्वरूप प्रकाशम् तत् किमर्थम् उच्यते नन अनेन तावत् ज्ञान विशेषेण परे पदार्थः प्रकाशन्ते परन्तु अस्य प्रकाशः कदाचित् भवति कदाचित् न भवति यदा तस्य प्रकाशः अस्तमितः यदा तस्य प्रकाशः न उदेति तस्मिन् समये अनेन प्रकाश्यत्वं भवति किल इति चेत् अनुदित अनस्तमित स्वरूप प्रकाशम् अशेषार्थ सिद्धि हेतुभूतम् अशेषार्थ सिद्धि हेतुभूतम् अनुभवम् अभिव्यनक्ति इति आत्मविदः परिहसन्ति तत्र आत्मविदः परिहसन्ति इति व्यनक्तीति न युक्तिमति इत्युक्तं किल तस्य व्याख्यानं तस्य श्लोकस्य व्याख्यानं भाष्यकर्ता कृतं मया पूर्वमेव उक्तम् अयं ग्रन्थः श्रीभाष्यग्रन्थः सिद्धित्रयस्य व्याख्यानरूपः एव तत्र तदायत्तप्रकाशः इत्युक्तं किल तदायत्तप्रकाशत्वम् अचित्वहेतुकम् तदायत्त प्रकाशः कुतः अचित्वात् तदायत्त प्रकाशत्वं कुतः अचित्वात् अनुदित अनस्तमित स्वरूप प्रकाशम् इत्यनेन नित्यत्वम् उच्यते अनुदित अनस्तमित स्वरूप प्रकाशम् इत्यनेन नित्यत्वम् उच्यते नित्यस्य पदार्थस्य प्रकाशः स्वरूप अभिन्न प्रकाशः अन्यापेक्षा नास्ति इति प्रदर्शयितुम् अनुदित अनस्तमित स्वरूप प्रकाशम् इत्युक्तम् किञ्च अहंकार अनुभवयोः स्वभावविरोधात् अनुभूतेः अननुभूतित्वम् अननुभूतित्वप्रसङ्गाच्च न व्यंतृव्यङ्ग्यभावः अत्र एवम् उच्यते अहंकारः वर्तते अनुभवः वर्तते अनयोः स्वभावः विरुद्धः अहंकारः जडः अनुभवस्तावत् न जडः अहंकारः जडः अनुभवस्तु प्रकाशस्वरूपः अहंकार अनुभवयोः स्वभावविरोधात् अनुभूतेः अननुभूतित्वप्रसङ्गाच्च किञ्च त्वयैव उक्तम् अनुभूतेः अनुभाव्यत्वे अननुभूतित्वप्रसङ्गः इति भवतैव इदानीम् उच्यते अनुभूतिः यदि परप्रकाश्या अनुभूतिः परप्रकाश्या इत्युच्यते तर्हि मया तदुक्तमेव अनुसन्धीयते अनुभूतिः यदि परप्रकाश्या तर्हि अननुभूति स्यादिति यथोक्तम् व्यङ्तृव्यङ्ग्यत्वमन्योन्यम् न च स्यात् प्रातिकूल्यतः व्यङ्गत्वेनभूतित्वम् आत्मनि स्याद्यथा घटे व्यङ्तृव्यङ्ग्यत्वमन्योन्यम् न च स्यात् प्रातिकूल्यतः व्यङ्तृव्यङ्ग्यभावः न भवति कुतः व्यङ्ग्यत्वे अननुभूतित्वम् इदानीम् अस्य श्लोकस्य विवरणम् पूर्वमेव कृतम् अस्य श्लोकस्य अभिप्रायः पूर्वमेव वर्णितः व्यङ्ग्यत्वे अननुभूतित्वम् आत्मनि स्याद् यथा घटे न च रविकरनिकराणाम्
स्वाभिव्यंग्य करतलाभिव्यंग्य तवत संविद अभिव्यंग्य अहंकार अभिव्यंग्यत्वं संविद साधीय पूर्वक्षिणा उक्तं रविकर निकर करतलेन करतलेन अभिव्यंज्यन्ते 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 इति रविकर निकराणां स्वाभिव्यंग्य करतलेन अभिव्यंग्यत्वं यथा स्वीक्रियते तद्वत् संविद अभिव्यंग्य अहंकार अभिव्यंग्यत्वं संविदा भवतु चेत् तत्र दृष्टान्तः अयुक्तः रविकर निकराणां करतल अभिव्यंग्यत्वमेव न स्वीक्रियते कथम् उतः करतलेन रविकर निकराणां अभिव्यक्तिरेव न स्वीक्रियते इति करतल प्रतिहत गतयो हि रश्मयः तत्र वदति अभिव्यक्तिः तत्र कापि नास्ति रश्मयः तत्र आगच्छन्ति करतलेन प्रतिहतिः भवति करतलेन प्रतिहतिः भवति तत्र तत्र प्रतिहत्य करतलेन प्रतिहतिः कस्य भवति गते प्रतिहति भवति प्रतिहतिर्भवति तस्य तदानीं किं भवति रश्मयः बहुलं स्वयमेव स्फुटतम् उपलभ्यन्ते किरणाः एवम् आगच्छन्ति अत्र करतलेन प्रतिहन्यमाना गतिः तर्हि किं भवति एते किरणाः उपरि गन्तुम् अशक्ताः तत्रैव व्यापृताः भवन्ति तस्ततः तर्हि अत्र बहुलम् उपलभ्यन्ते तेन किं भवति बहुलं रविकरणानाम् उपलब्ध्य बहुलं रविकरणानाम् उपलब्ध्य अस्माभिः रविकरणाः अत्र प्रकाश्यन्ते हस्ततलेन इति चिन्त्यते करतलेन ते न प्रकाशन्ते ते किरणाः तथैव भवन्ति ते किरणाः तथैव भवन्ति ते किरणाः तथैव भवन्ति प्रतिहतिः भवति चेत् तत्र आधिक्येन उपलभ्यन्ते इदं तु स्पष्टं भवति किल तत्र एकः किरणः अत्र आगच्छति अत्र प्रतिहतिः भवति गतेः गतेः प्रतिहतिर्भवति चेत् किं कुर्यात् सः किरणः उपरि गन्तुम् अशक्तः तर्हि इतः एव व्युत्क्रमेण इतस्ततः प्रचरति तथैव बहवः किरणाः तर्हि किं वयाति किरणबाहुल्यम् अत्र उपलभ्यते अनन्तरं किञ्च अस्य संवित्स्वरूपस्य आत्मनः अहङ्कारनिवर्त्य अभिव्यक्तिः किं स्वरूप किं रूप न तावद् उत्पत्तिः एवञ्च तद्बाहुल्यमात्रहेतुत्वात् करतलस्य नाभिव्यञ्जकत्वं बाहुल्यं प्रति करतलं कारणम् अभिव्यञ्जकत्वं तु तत्र नास्ति किञ्च अस्य संवित्स्वरूपस्य आत्मनः अहंकार निर्वर्त्या इत्यस्ति अहंकार निर्वर्त्या अभिव्यक्तिः किं रूप अहंकारेण अभिव्यक्तिर्भवति इति उच्यते किल सा किं रूप न तावद् उत्पत्तिः इयम् अभिव्यक्तिः किं रूप न तावद् उत्पत्तिः अभिव्यक्तिः उत्पत्तिरूप चेत् उत्पत्तिर्वा प्रकाशो वा उत्पत्तिश्चेत् संविदः कथम् उत्पत्तिः भवति संविधि संवित् नित्या इत्युक्तम् स्वतःसिद्धतया अनन्योत्पाद्यत्व अभ्युगमात् तत्र किं वक्तव्यं भगवता संविदः नित्यत्वात् किल वक्तव्यं तथा पङ्क्तिर्नास्ति स्वतःसिद्धतया अनन्योत्पाद्यत्व अभ्योगमात् पङ्क्तिरस्ति एतावती बृहती पङ्क्तिः कुतः चेत् सैव स्वप्रकाशेव अनुभूतिः स्वप्रकाशेव नित्या च इति पूर्वम् उक्तम् स्वप्रकाशत्वादेव नित्यत्वम् उक्तम् तत् स्मारयति स्वतःसिद्धतया इत्यस्य
स्वतसिद्धतया अन्य अन्याधीन सज्जिकत्वा भावात् अनन्योत्पाद्यत्व अभ्योगमादि पंक्ति अयुक्त इति अर्थवर्णनम अयुक्त यतः हेतु साध्यो अविशेष प्रसंग अतः स्वतसिद्धतया इत्यस्य सुप्रकाशित्वादि चर्चा तदीय युक्तिम स्मारयित्वा परिहसति स्वतसिद्धत्वादेव किल अनुभूतिः स्वयं सति स्वप्रागभावम् न अवगमयितुं प्रभवति इत्यादिकम् उक्तम् नापि तत्प्रकाशनम् अनुभूतिः अभिव्यज्यते इत्यस्य प्रकाशते इत्यर्थः अनुभूतिः अभिव्यज्यते इत्यस्य उत्पद्यते इति अर्थः प्रकाशते इत्यर्थः चेत् तदेव पूर्वे खण्डितम् अनुभवान्तर अनुभाव्यत्वं नास्ति अनुभवान्तर अनुभाव्यत्वाभावात् इति तत्र वदति तस्याः अनुभवान्तर अनुभाव्यत्वाभावादि पङ्क्तिरस्ति अनुभवान्तर अनुभाव्यत्वादित्यस्ति अत्र प्रश्नः क्रियते अहङ्कारस्तु अनुभवान्तरं नास्ति किल अनुभवान्तरेण अनुभूतेः अनुभाव्यत्वं नास्ति इति किल उक्तम् अहंकारेण प्रकाशनं भवति चेत् को दोषः इति चेत् अहंकारेण प्रकाशनम् इत्यस्य कोऽर्थः अहंकाराधीन अनुभवविषयत्वम् सः अनुभवः अनुभवान्तरं किल सः अनुभवः अनुभूत्यपेक्षया अनुभवान्तरं तत एव च तस्य तत एव च न तदनुभवसाधन अनुग्रहः इदानीं तु तृतीयपक्षः उत्पद्यते प्रकाश्यते अनुग्राह्य अनुगृह्यते तदनुभवसाधन अनुग्रहः नाम अनुभूतिः अनुभूतिः अभिव्यज्यते इत्यस्य अनुभूत्यनुभव साधन अनुग्रहः भवति अहङ्कारेण इति अनुभूतेः आयमाशयः अहङ्कार अनुगृहीत अहङ्कार अनुगृहीत साधन जन्य अनुभवविषयत्वम् इदमेव अभिव्यक्तिपदार्थः अहङ्कार अनुगृहीत साधनजन्य अनुभवविषयत्वम् इति तत्र पृच्छति सहिद्विध अनुभवसाधन अनुग्रहः अनुभवः अनुभूतेः अनुभवः इत्येव अयुक्तम् अत एव इति उक्तं तत्रैव खण्डनं जातं दोषान्तरं वदति अनुभवः अनुभूतेः अनुभवः अस्ति इति मन्यताम् अनुभवस्य साधनं साधनस्य अनुग्रहः इत्युक्तम् तत्र वदति साधन अनुग्रहो नाम इति कर्तव्यता किल अनुभूतिविषयकः यः अनुभवः तत्साधन उपकारकत्वम् अहङ्कारे अस्ति अनुभूतेः यः अनुभवः तत्साधन अनुग्राहकत्वम् तत्साधनं प्रति इति कर्तव्यतात्वमस्ति इति तत्र वदति कथम् अनुग्रहः भवितुमर्हति पश्यतु जातिः गृह्यते व्यक्तिः अनुग्राहिका अनुभवसाधन अनुग्राहिका निजमुखं गृह्यते दर्पणः अनुभवसाधन अनुग्राहिका अनुभवसाधन अनुग्राहिका कोऽर्थः इति चेत् अनुभवः अनुभवसाधनं किम् नयनम् नयनेन हि निजमुखं गृह्यते आदर्श्य तर्हि अनुभवसाधनं नयनम् अथवा नयन इन्द्रियसम्बन्धः तदेव साधनम् नयनेन्द्रियसम्बन्धं प्रति हेतुः कः आदर्शः
आदर्शः अस्ति चेदेव नयनेन्द्रिय सम्बन्धः भवति। आदर्शः नास्ति चेत् मुखस्य मम मुखस्य मम नयनस्य सम्बन्धः कथं भवति? आदर्शेन किल भवति? इन्द्रिय सम्बन्धः अनुभवहेतुः, अनुभवसाधनम्। तत्र हि तद्हेतुत्वं तद्हेतुत्वं दर्पणस्य। तथैव जातिः गृह्यते गोत्वादिः, गोत्वादिग्रहणे व्यक्तिः, गोत्वादिग्रहणे व्यक्तिः कारणम्। कथं? गोत्वग्रहणम्, गोत्वग्रहणं प्रति इन्द्रियसम्बन्ध एव कारणम्। इन्द्रियसम्बन्धं प्रति व्यक्तिः हेतुः, यतः व्यक्तिः वर्तते अत एव इन्द्रियसम्बन्धः गोत्वे भवति। इन्द्रियसम्बन्धः गोत्वे व्यक्तिद्वारा किल भवति इति अयमेकः विषयः। द्वितीयः अंशः बोद्धृगतकल्मष अपनयनद्वारा, बोद्धृगतकल्मष अपनयनद्वारा परतत्व अवबोधने साधनस्य शास्त्रस्य समाधिना। तत्र पश्यतु बोद्धृगतकल्मष अपनयनं क्रियते। तत्र पश्यतु कश्चित् इदानीं बोद्धः वर्तते, परतत्वं ज्ञातुमिच्छति, तत्र तस्य किं भवति? परतत्व अवबोधने शास्त्रं साधनं, तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यं व्यवस्थितम्। शास्त्रं प्रमाणं, प्रवृत्ति कारणं, प्रवृत्तिकरणं शास्त्रम्, अनुभवसाधनं शास्त्रम्। शास्त्रं शमदमादिना तत्र किं करोति? शमदमादिना उपकृतं सत् शास्त्रं बोधयति। शास्त्रम् इदानीं भवद्भिः शास्त्रं पठ्यते, भवतां शास्त्रेण तत्र तत्त्वं ज्ञातुं न शक्येत यदि एतदनुगुणशमदमादिकं भवतां नास्ति। सर्वदा कोपः भवति, सर्वदा राजसगुणः भवति, अन्यत्र बुद्धिः भवति चेत् शास्त्रम् अधीतमपि क्रमितुं न जनयति किल। तत्र बोद्धृगतकल्मषादिकम् अपनयति शमदमादिकम्, शमदमादिकम् यथा परतत्व अवबोधने साधनस्य शास्त्रस्य शमदमादिना। यथोक्तम् करणानां अभूमित्वात् न तत्सम्बन्धहेतुतम् हेतुता, करणानाम् अभूमित्वात्, अभूमित्वात् अविषयत्वादित्यर्थः, अहमर्थस्य बोद्धृत्वात् न स तेनैव शोध्यते इति उत्तरार्थम्। अयम् आशयः अभूमित्वादित्यस्य अविषयत्वादित्यर्थः। यत्र इन्द्रियाणाम् विषयः न भवति अनुभूतिः, इन्द्रियाणाम् अनुभूतिः विषयश्चेत् भवता किम् उक्तम्? जातिः निजमुखं वा दृष्टान्तीकृतम्? जातिः निजमुखं वा इन्द्रियस्य विषयः? इन्द्रियस्य विषयः तद्वत् अनुभूतिः, इन्द्रियविषयः नास्ति। अतः इन्द्रियस्य अनुभूतेश्च यः सम्बन्धः अनुभवसाधनमित्युच्यते तत्र अनुग्राहकं वर्तते किम्? अन्तःकरणम् इति वक्तव्यम्, परन्तु तथा वक्तुं न शक्यते। द्वितीयं बोद्धृगतकल्मष अपनयनद्वारा इत्युक्तं किल, अहमर्थस्य बोद्धृत्वात् न च तेनैव शोध्यते। तत्र बोद्धृगतकल्मष अपनायकत्वम्, दृष्टान्ते समाधीनाम् उक्तम्, दार्ष्टान्तिके अहमर्थस्य वक्तव्यम्। अहमर्थः किल बोद्धा तव मते? अहमर्थः एव स्वगतकल्मष अपनयनद्वारा करणानुग्राहकः भवति इति कथं वक्तुं शक्यते? प्रयाजः दर्शपूर्णमास अनुग्राहकः, दर्शपूर्णमासौ एव दर्शपूर्णमासयोः अनुग्राहको भवतः वा? तथा न भवति किल। किञ्च तत्र उत्तरार्थं भाष्ये नास्ति, अहमर्थस्य बोद्धृत्वात् न स तेनैव शोध्यते इति। किञ्च
अनुभूते अनुभाव्यत्व अभ्युपमे अहमर्थेन न तदनुभव साधनानुग्रह सुवच अहमर्थस्य बोधृत्व स्वीक्रियते चेदपि अहमर्थस्य अनुभाव्यत्व स्वीक्रियते चेदपि अहमर्थेन न तदनुभव साधन अनुग्रह सुवच अनुभूते अनुभाव्यत्व स्वीक्रियते तथापि अहमर्थः तदनुभव साधनानुग्रहं न करोति कुतः सही अनुभाव्य अनुभव उत्पत्ति प्रतिबंध निरसनेन भवेत् इति एतावत् पर्यन्तं अनुभूति स्वभावं आश्रित्य अनुभूति स्वभावं आश्रित्य अनुभूति विषयक अनुभव साधनानुग्रहः अहमर्थेन कर्तुं न शक्यते इदानीं अनुभूति स्वभावः न स्वीक्रियता अनुभूति स्वभावः किं भवति अनुभाव्यत्वाभावः सः स्वभावः न स्वीक्रियता न चिन्त्यता तथापि नाम अनुभाव्यत्वं स्वीक्रियते चेदपि अहंकारस्य व्यञ्जकत्वं वक्तुं न शक्यते इति सही अनुभाव्य अनुभवोत्पत्ति प्रतिबंध निरसनेन भवे अनुभाव्य अनुभव अनुभाव्य अनुभूति अनुभाव्य अनुभूति तदनुभव उत्पत्ति प्रतिबंध निरसनेन तदनुभव उत्पत्ति प्रतिबंध निरसनेन तस्य तावत् अनुग्राहकत्वं वक्तव्यम् यथा रूपादिग्रहणोत्पत्ति निरोधि संतमस निरसनेन चक्षुषो दीपादिना न चेत् तथाविधं निरसनीयं संभाव्यते तत्र रूपादिग्रहणोत्पत्तिं प्रति प्रतिबंधकं किं संतमसं संतमसं नाम तमः तमसः पर्यायशब्दः भवति संतमसम् इति संतमसस्य निरसनं तत्र दीपः करोति चक्षुः अनुभवसाधनं दीपेन अनुभव रूपादिग्रहणोत्पत्ति प्रतिबंध निरस्यते प्रतिबंध किं कृतः संतमस कृतः तत् प्रतिबंध निरसनं क्रियते तद्वत् अतः किं निरस्यते अहंकारेण किं निरस्यते अहंकारेण अनुभूति विषयक अनुभवोत्पत्ति प्रतिबंधः कोऽपि निरसनीय किल कोऽपि नास्ति तदेव वदति न तावत् संविदात्मगतम् तज्ज्ञानोत्पत्ति निरोधी किञ्चिदपि अहंकार अपनयमस्ति न तावत् संविदात्मगतम् तज्ज्ञानोत्पत्ति निरोधी किञ्चिद् अहंकार अपनयमस्ति अस्ति हि अज्ञानमिति चेत् अज्ञानमस्ति किल अज्ञानं तत्र यथा तमः निरस्यते तद्वत् अहंकारेण अनुभूतिविषयक अनुभवसाधन अनुग्रह एवं क्रियते साधन अनुग्रह एवं क्रियते अनुभवोत्पत्ति प्रतिबंधकम् अज्ञानं निरस्यते इति चेत् अज्ञानम् अहंकारेण कथं गच्छति अज्ञानम् हि तत्त्वसाक्षात्कारेण गच्छति अखण्डार्थवृत्त्या गच्छति इति नवीन अद्वैतिनः प्राचीन अद्वैतिनः किं वदन्ति निवर्तकज्ञानेन गच्छति तत्त्वज्ञानेन गच्छति इति वदन्ति ज्ञानमेव हि अज्ञानस्य निवर्तकम् न च संविदाश्रयत्वम् अज्ञानस्य सम्भवति किञ्च संविदि कश्चित् पदार्थः वर्तते यः पदार्थः संविद्विषयक अनुभवोत्पत्तिं प्रतिबध्नाति स पदार्थः कः दीपस्थले पश्यतु घटे तमस्सम्बन्धः इत्यस्य पदार्थः वर्तते तमः वर्तते स पदार्थः दीपेन निरस्यते ततः चक्षुः अनुभवं जनयति अनुभवं जनयति तद्वत् अत्र तादृश कश्चित् पदार्थः नास्ति तादृशपदार्थः कश्चित् नास्ति न च कुतः
घटे यथावा तपस्संबंध वर्त तमोवा वर्तते तद्वत् स्तंभिनी अज्ञानं वर्तते इति वक्तुं न शक्यते। तत्र सप्तविधानोपपत्तिषु आश्रयानुपत्ति प्रथम न च संविदाश्रयत्वं अज्ञानस्य संभवति ज्ञान समानाश्रयत्वात् तत् समान विषयत्वाच्च ज्ञान समान विषयत्वात् ज्ञानं यद्विषयकं तद्विषयकमेव अज्ञानं भवति। ज्ञानं यत्र भवति तत्रैव अज्ञानं भवति। तन् मम अज्ञानं वर्तते घट विषयक अज्ञानं वर्तते मम घट विषयक ज्ञानं भवति चेत् अज्ञानं गच्छति घट विषयकम् अज्ञानं घटज्ञानेन गच्छति परन्तु घटज्ञाने घट विषय अज्ञानं तिष्ठति वा। उभयो समानाधिकरण्यं भवति समान विषयकत्वं भवति परन्तु संविधि अज्ञानं न भवति। संविद्रूपः यः आत्मा तत्र ब्रह्मात्मैकत्व विज्ञानम् इति शब्दः पूर्वं प्रयुक्तः किल तत्र ब्रह्मणः आत्मैकत्व विज्ञानम् इति व्युत्पत्तिः आचार्यैः अनुगृहीता इति ग्रन्थे मया दृष्टा। ब्रह्मणः आत्मैकत्व विज्ञानम् मया अर्थः सम्यक् उक्तः तत्र जीवपरमात्मनः ऐक्यज्ञानम् यथा ज्ञानाश्रयत्व प्रसक्ति शून्येन शून्यत्वेन घटादेः न अज्ञानाश्रयत्वं तथा ज्ञानमात्रेपि ज्ञानाश्रयत्वाभावेन न अज्ञानाश्रयत्वं स्यात्। ज्ञायते वा घटः ज्ञानाश्रयत्व प्रसक्तिरस्ति वा? नास्ति। अतः तत्र अज्ञानं नास्ति। अद्वैतिनः वदन्ति अज्ञानं कुत्र वर्तते? चैतन्ये एव वर्तते इति वदन्ति। घटादिषु अज्ञानं नास्ति। घटादिः जडः तत्र ज्ञानप्रसक्तिः नास्ति ज्ञानाश्रयत्वप्रसक्तिर्नास्ति चेत् घटे अज्ञानं कथं भवति? अज्ञानं हि चैतन्यमेव आवृणोति। चैतन्यम् आवृत्य किं करोति? विक्षेपं करोति। घटम् आवृत्य किं करिष्यति? घटस्य ज्ञानाश्रयत्वप्रसक्तिशून्यत्वात् अज्ञानाश्रयत्वं यथा नास्ति तथा भवदुक्त चैतन्याश्रितत्वमपि अज्ञानस्य नास्ति। ज्ञाने ज्ञानाश्रयत्वप्रसक्तिर्नास्ति एव तर्हि चैतन्यं तु अत्र अज्ञानं किं करोति? प्रकाशं निर्णति। प्रकाशप्रसक्तिः कस्य अस्ति? चैतन्यस्य अस्ति। अतः चैतन्यस्यैव अज्ञानं भवति। घटस्य जडस्य प्रकाशप्रसक्तिशून्यस्य कथम् अज्ञानम् इति अद्वैतः पृच्छन्ति। भगवान् तु पृच्छति घटस्य प्रकाशाश्रयत्वं नास्ति अतः घटे अज्ञानं मास्तु। ज्ञानेपि तत्र अज्ञानं कथं भवति? ज्ञानस्यापि ज्ञानाश्रयत्वं नास्ति। ज्ञानाश्रयत्वप्रसक्तिशून्ये ज्ञाने अज्ञानाश्रयत्वं कथं भवति इति अत्र किञ्चित् वक्तव्यम् ज्ञानाश्रयत्वप्रसक्तिशून्ये इति उच्यते किल। अद्वैतिनः वदन्ति अनुभूतिः प्रकाशस्वरूपा। प्रकाशस्तावत् तमसा आव्रियते। अज्ञानं तमस्थानीयम्। अज्ञानेन तमस्तुल्येन किम् आव्रियते? ज्ञानम् आव्रियते, चैतन्यम् आव्रियते। चैतन्यम् आव्रियते ज्ञातं वा? को दोषः इति पृच्छन्ति ते। तेषां प्रश्नः ज्ञायते वा? भवद्भिस्तु किम् उच्यते? ज्ञानमात्रेपि ज्ञानाश्रयत्वं नास्ति इति भगवता उच्यते अत्र। तत् कथं सङ्गच्छति? अत्र एवम् आशयः। ज्ञानं प्रकाशस्वरूपं तस्य तु तमसा आवरणं तु इष्यते। तमसा आवरणं तु वक्तव्यम्।
घटस्य कथम तमसा आवरणम वक्तुम शक्य घटस्य कथम अज्ञानेन आवरणम वक्तुम शक्यते इति किल अद्वैतिना उच्यते तथा कश्चित् दोषः वर्तते अज्ञानम तावत् ज्ञानेन निवर्त्यम् ज्ञान निवर्त्यम् अज्ञानम् ज्ञान समानाधिकरणमेव भवति ज्ञान वृत्ति न भवति सदृष्टान्तः अत्र नास्ति सदृष्टान्तः अत्र नास्ति कुतः इति चेत् तत्र प्रकाश प्रकाशस्वरूपो दीपः दीपः तमसा आवर्त्यते इत्युच्यते तद्वदिदं नास्ति तत्र निवर्त्य निवर्तकभावः दीपेन तमः निवर्त्यते तद्वत् अज्ञानं ज्ञानेन निवर्त्यते तावन्मात्रेण तेन इदं पृष्टं तावन्मात्रेण इदं पृष्टं परन्तु भगवता किम् उच्यते अज्ञानं तावत् ज्ञानसमानविषयकम् ज्ञानसमानाश्रयम् च इत्युच्यते दृष्टान्तदार्ष्ट्यान्तकयो वैषम्यम् इति एकम् समाधानम् न दृष्टान्तदार्ष्ट्यान्तकयो वैषम्यम् नास्ति इत्युच्यते चेदपि अस्माकम् विरोधः नास्ति दीपः यम् पदार्थम् प्रकाशयति तम् पदार्थम् तमः आवृणोति तमः स्थगयति तमः विरोधि भवति प्रकाशविरोधि तस्य पदार्थस्य प्रकाशने तमः विरोधि भवति दीपः यम् पदार्थम् प्रकाशयति तस्य पदार्थस्य प्रकाशे तमः विरोधि भवति अनन्तरम् दीपस्य तमसश्च समान आश्रयत्वे अस्ति दीपाश्रितत्वम् तमसः नास्ति दीपः यस्मिन् प्रदेशे वर्तते दीपः वा प्रभा वा यस्मिन् प्रदेशे वर्तते तस्मिन् प्रदेशे तमः भवति दीपवृत्तित्वम् तमसः केनापि नोच्यते दीपवृत्तित्वम् तमसः केनापि नोच्यते तमसः केनापि नोच्यते अतः दीपदृष्टान्तः अपि अस्माकम् अनुकूलः एव अतः प्रकाशत्वात् अनुभूतेः अज्ञानाश्रयत्वम् तत्र सम्भवति इति तैः उच्यते किल तदयुक्तम् संविदः अज्ञानाश्रयत्व अभ्युपगमेऽपि आत्मतया अभ्युपगतायाः तस्याः ज्ञानविषयत्व अभावेन ज्ञानेन न तद्गत अज्ञाननिवृत्तिः किञ्च संविदः अज्ञानाश्रयत्वम् स्वीक्रियताम् अज्ञानाश्रयत्वम् स्वीक्रियते चेत् तत्र अज्ञानाश्रयत्वम् संविदः स्वीक्रियते चेत् अपि आत्मा संवित् तस्याः ज्ञानविषयत्वम् नास्ति अतः ज्ञानेन तद्गत अज्ञानम् कथम् गच्छति अयमपि विषयः आश्रयानुपत्त उक्तः ज्ञानम् हि अज्ञानस्य आश्रयः न भवति पूर्वोक्तयुक्त्या ज्ञानम् अज्ञानस्य आश्रयः भवति इत्युच्यताम् भवति इत्युच्यताम् तदानीमपि कृत्वा चिन्तया तदानीमपि तत्त्वज्ञानेन अज्ञानं न गच्छति कुतः इति चेत् तत्त्वज्ञानस्य ज्ञानम् न विषयः अनुभूतिर्न विषयः अनुभूतिः अननुभाव्या तत्त्वज्ञानम् किम् विषयकम् अनुभूतिविषयकम् अनुभूतिविषयकेन तत्त्वज्ञानेन अनुभूतिनिष्ठम् अज्ञानम् गच्छति इति वक्तव्यम् अनुभूतिविषयकम् तत्त्वज्ञानम् कथम् भवितुमर्हति अनुभूतेः विषयत्वाभावात् तदेव वदति ज्ञानम् हि स्वविषये एव अज्ञानम् निवर्तयति अनुभूतिस्तु ज्ञानस्य विषयः नास्ति यथा रज्ज्वादौ ज्ञातम् वा अतो न केनापि कदाचित् संविदाश्रयम् अज्ञानम् उच्छिद्यते केनापि कदापि संविद्वृत्ति अज्ञानम् न अपनीयेत तदेव वदति अस्य च
सतसदनिर्वचनीयस्य अज्ञानस्य स्वरूपमेव दुर्निरूपमिति उपरिष्टात् वक्ष्यते। सतसदनिर्वचनीयम् इदम् अज्ञानमस्ति किल, अस्य अज्ञानस्य स्वरूपमेव दुर्निरूपम् इति उपरिष्टात् वक्ष्यते। तत्र आश्रयोस्य स्थिरोधस्य स्वरूपं सतसदन्यता आश्रयः अस्य स्थिरोधिः स्वरूपं सदसदन्यता नोपपद्यते इति अन्ते पदम् अन्ते वर्तते। आश्रयः नोपपद्यते, तिरोधिः तिरोधानं नोपपद्यते, स्वरूपं नोपपद्यते, सदसदन्यता सदसद्भिन्नत्वम् अनिर्वचनीयत्वं नोपपद्यते। अनन्तरं प्रमाणञ्च प्रमाणं निवर्तकं निवृत्तिर्नोपपद्यते इति श्लोकः भवति। मानं निवर्तकं चैव निवृत्तिर्नोपपद्यते, प्रमाणमपि नोपपद्यते, प्रमाणानुवृत्तिः निवर्तकमपि नोपपद्यते, निवृत्तिरपि नोपपद्यते। सप्तविध अनुपत्तयः अत्र वर्तन्ते। तदेव अत्र उच्यते स्वरूपमेव दुर्निरूपमिति उपरिष्टाद् वक्ष्यते। ज्ञानं हि स्वविषय एव अज्ञानं निवर्तयति। रज्जौ अज्ञानं भवति, सर्पः इति भ्रान्तिः भवति। नायं सर्पः रज्जुरेषा इति ज्ञानं रज्जुविषयक अज्ञानं निवर्तयति। स्वविषये इत्यत्र अस्ति किल सप्तम्यः निरूपकत्वमर्थः, स्वविषयकम् अज्ञानं निवर्तयति। स्वविषये इति सप्तम्यः वृत्तित्वं नार्थः, विषयनिष्ठम् अज्ञानं निवर्तयति इति तु नास्ति। स्वविषये स्वविषयविषयकम् अज्ञानं निवर्तयति। स्वविषये विषयशब्दः विशेष्यपरः, तत्र सप्तम्यः विशेष्यत्वमर्थः, स्वविषयविशेष्यक अज्ञानं निवर्तयति इति तत्र अर्थः। अनन्तरं दुर्निरूपं सदसदनिर्वचनीयं भवदभिमतम् अज्ञानम् इति उपरिष्टाद्वक्ष्यते इत्युक्तम्। ज्ञानप्रागभावरूपस्य च अज्ञानस्य ज्ञानोत्पत्तिविरोधित्वाभावेन इति ग्रन्थः। अज्ञानं नाम अतिरिक्तपदार्थः इति कृत्वा एतावत्पर्यन्तं भाषितम्। अतिरिक्तपदार्थः इति न, अज्ञानं नाम भ्रान्तिः स्वमते। तन्मते अज्ञानं नाम अतिरिक्तपदार्थः, इदं रजतम् इति ज्ञानं भवति किल। तत्र एवं ज्ञानं भवति, अहं घटं न जानामि इति अनुभवः भवति। अयम् अनुभवः अज्ञानविषयक अनुभवः, अज्ञानविषयकसाक्षी इति दैरुच्यते। अयम् अहं घटं न जानामि इत्युक्तौ तार्किकः कथं वदेयुः, घटविषयकज्ञानाश्रयत्वा भवान् अहम् इति शब्दबोधं वदेयुः। किन्तु ते वदन्ति अहं घटं न जानामि, घटविषयक अज्ञानवान् अहम् इति साक्षिज्ञानम्। अनुयोसायस्थाने तैः साक्षिज्ञानं स्वीक्रियते, तदपि परिभाषायाम् उक्तमस्ति। ज्ञानप्रागभावरूपस्य च अज्ञानस्य ज्ञानोत्पत्तिविरोधित्वाभावेन, यदि अज्ञानं ज्ञानप्रागभावरूपम् इति स्वीक्रियते तर्हि सुतरां ज्ञानोत्पत्तिं प्रति ज्ञानप्रागभावः कथं विरोधस्य प्रति तु अनुकूलः। कार्यं प्रागभावप्रतियोगी इति किल तर्कसङ्ग्रहे अस्ति। ज्ञानप्रागभावरूपस्य च अज्ञानस्य ज्ञानोत्पत्तिविरोधित्वाभावेन न तन्निरसनेन तज्ज्ञानसाधन अनुग्रह। तन्निरसनेन ज्ञानप्रागभावनिरसनेन तज्ज्ञानसाधनस्य अनुग्रहः। ज्ञानप्रागभावो नाम अनुभूतिविषयकज्ञानप्रागभावः।
तस्य प्रागभावस्य निरसनेन अनुभूति विषयक ज्ञान साधनस्य अनुग्रह इति न मन्तव्य। अतः न केनापि प्रकारेण अहंकारेण अनुभूते अभिव्यक्ति। अन्यदपि उच्यते स्वाश्रयतया अभिव्यंग्य अभिव्यंजनम् अभिव्यंजकानां स्वभावः इति सः उक्तम्। अभिव्यंजकानां का स्वभावः? स्वाश्रयतया अभिव्यंग्य अभिव्यंजनम् अंतःकरणम् अहंकारः स्ववृत्तित्वेन अभिव्यंग्य अभिव्यंग्यभूत अनुभूतिम् अभिव्यंजयति अभिव्यनक्ति इति तेन उक्तम्। तत्र उदाहरणं प्रदर्शितम्। आदर्शः वर्तते। आदर्शः किं करोति? स्ववृत्तित्वेन मुखम् अभिव्यनक्ति अभिव्यंग्यभूतं मुखं स्ववृत्तित्वेन अभिव्यनक्ति न च स्वाश्रयतया अभिव्यंग्य अभिव्यंजनम् अभिव्यंजकानां स्वभावः इति ज्ञातं वा? कुतः नास्ति अयं नियमः? कुतः नास्ति? पूर्वपक्षिणा किमुक्तम्? अहंकारः स्ववृत्तित्वेन अनुभूतिम् अभिव्यनक्ति इत्युक्तम्। खण्डनं क्रियते प्रदीपादिषु आदर्शनादिति। प्रदीपस्तु स्ववृत्तित्वेन घटादिकम् अभिव्यनक्ति वा? किञ्च किं करोति प्रदीपः? यथावस्थित यथावस्थित पदार्थ प्रतीत्यनुगुण स्वाभाव्यात् ज्ञान तत्साधनयोः अनुग्राहकस्य च। सम्यक् वदति। ज्ञानं तत्साधनं तदनुग्राहकम् एतत् त्रयमपि किं करोति? यथावस्थित पदार्थ प्रतीति अनुगुण स्वभाव यथावस्थित पदार्थ प्रतीति अनुगुण स्वभावम् कुर्था। ज्ञानं किं करोति? वस्तु यथा वर्तते तथा विषयीकरोति। ज्ञान साधनं किं करोति? यथावस्थित पदार्थ प्रतीति अनुगुण स्वभाव प्रतीति अनुगुण्यं वर्तते तत्र। तत्साधन अनुग्राहकं किं करोति? तदपि तत्रैव उपयुज्यते। अत्र पंक्तिः किञ्चित् कठिना। यथावस्थित पदार्थ प्रतीति अनुगुण स्वाभाव्याच्च ज्ञान तत्साधनयोः अनुग्राहकस्य च इति पंक्तिरस्ति। ज्ञान साधनं प्रतीति अनुगुण स्वभावम् ज्ञान साधन अनुग्राहकं प्रतीति अनुगुण स्वभावम् परंपरया ज्ञानं प्रतीतिरेव भवति। प्रतीति अनुगुण स्वभावत्वं ज्ञानस्य कथं भवति? इयं पंक्ति शोधनीया। यथावस्थित पदार्थ प्रतीति अनुगुण स्वाभाव्याच्च इति वर्तते किल तत्र। एवं प्रश्नः ज्ञातो वा? मम प्रश्नः ज्ञातो। अतः प्रतीति शब्दस्य आचार्यैः व्याख्यानं कृतं व्यवहार योग्यता। यथावस्थित पदार्थ व्यवहार योग्यता अनुगुण स्वाभाव्याच्च। तत्र व्यवहारः यथावस्थित पदार्थ व्यवहारः यथावस्थित पदार्थ व्यवहार योग्यता अनुगुण्यं तावत् त्रयाणामपि संभवति। ज्ञानं तु स्वतः प्रमाणम्। स्वतः प्रमाणं नाम स्वतः ज्ञानं प्रमेयो भवति। प्रमेयो उत्पद्यते प्रमेयो ज्ञायते। तर्हि ज्ञानं स्वतः प्रमा भवति किल। ज्ञानस्य स्वतः प्रमात्वात् यथावस्थितव्यवहारयोग्यता तस्य अस्ति। तत्साधनस्य तदनुग्राहकस्य च तदविशिष्टम् तच्च स्वतः प्रामाण्यन्यायसिद्धम्। अत्र स्वतः प्रामाण्यन्यायसिद्धम् इत्यस्ति किल तस्य व्याख्यानं तत्र श्रुतप्रकाशिकायाम् अस्माकं मते स्वतः प्रमात्वमेव स्वीक्रियते इति प्रतिपादितमस्ति। व्याख्यानरूपेण प्रतिपादितमस्ति अस्माकं मते स्वतः प्रमात्वमेव स्वीक्रियते इति प्रतिपादितमस्ति। तत् सारतया अहं वदामि। सर्वं ज्ञानं स्वतः प्रमाणम्।
कुतः स्वतः प्रामाण्यं स्वीक्रियते इति चेत् अर्थतो गत्वा नैयायिकेन परतः प्रामाण्यवादिन अनुव्यवसायस्य स्वतः प्रामाण्यं स्वीकर्तव्यम्। अन्येन सद्गत प्रमात्वं न स्वीक्रियते, अन्येन सद्गत प्रमात्वं न प्रकाश्यते, तथा सति अनवस्था प्रसंगात्। किञ्च ईश्वर ज्ञानस्य प्रमात्वं अन्येन ज्ञानेन तु न ज्ञायते इत्यादिकं तु बहु विस्तरेण उक्तमस्ति। तत्त्वमुक्तकलापे नायकसरे वर्तते इदं। तच्च स्वतः प्रामाण्यं न्यायसिद्धं न च दर्पणादिः मुखादे अभिव्यञ्जकः। अन्यदपि उक्तं, दर्पणः मुखादे अभिव्यञ्जकः भवति, दर्पणः स्ववृत्तित्वेनैव मुखम् अभिव्यञ्जयति इत्युक्तम्। दर्पणस्तु न मुखम् अभिव्यञ्जयति अपि तु चाक्षुष तेजप्रतिफलनरूपदोषहेतुः। दर्पणः किं करोति, चाक्षुषरश्मिः गच्छति, तत् रश्मीनां प्रतिफलनं करोति। प्रतिफलनम् एव दोषः, चाक्षुषरश्मीनां प्रतिफलनरूपदोषः दोषं प्रति हेतुः। तद्दोषकृतश्च तत्र अन्यथावभासः, तेन दोषेणैव मुखं दर्पणस्थतया ज्ञायते। तत्र पश्यन्तु, दर्पणस्वच्छपदार्थः, स्वच्छपदार्थत्वात् चाक्षुषरश्मीनां प्रतिफलनं तत्र भवति, प्रतिफलनमेव दोषः। मम पुरतः इदानीं तत्र भित्तिः वर्तते, भित्तौ चक्षुरश्मीनां प्रतिफलनं नास्ति, सा भित्तिः स्वच्छपदार्थो नास्ति। स्वच्छपदार्थश्चेत् किं करोति, मम चक्षुरश्मीनां प्रतिफलनं करोति। प्रतिफलने सति किं भवति, रश्मयः तत्र किं भवति, प्रतिहताः सत्यः मुखं गृह्णन्ति, मुखं तत्रस्थतया गृह्णन्ति, दर्पणस्थतया गृह्णन्ति। नयते वा अयम् अन्यथावभासः, दोषः इत्युच्यते। तद्दोषकृतश्च तत्र अन्यथावभासः। अभिव्यञ्जकस्तु आलोकादिरेव अभिव्यञ्जकः भवति, अभिव्यञ्जकः आलोक एव न दर्पणः। अत्र किञ्चित् स्वारस्यम्, अग्रे प्रमाणानुपत्तिप्रकरणे दर्पणे मुखज्ञानं यदस्ति तदपि सत्यम् इति उच्यते, तदपि यथार्थज्ञानमिति भाष्यकृता वक्ष्यते, यथार्थज्ञानमिति वक्ष्यते, तत्र प्रक्रिया प्रदर्श्यते। भगवता कानिचन भ्रमात्मकज्ञानानि स्वीकृत्य अत्र भ्रमः, अत्रापि अन्यथाख्यातिर्नास्ति, अत्रापि अन्यथाख्यातिर्नास्ति इति प्रतिपाद्यते। प्रकरणपञ्चिकायां सा रीतिः वर्तते, तां रीतिम् आश्रित्य क्रममात्रे तां रीतिम् आश्रित्य स्वसिद्धान्तरीत्या उपवादनं कृतमस्ति। क्रममात्रे प्रकरणपञ्चिकारीतिः आश्रिता, तत्र उपवादनं तावत् अस्मत्सिद्धान्तरीत्या क्रियते। दोषत्वम् इति तत्र दोषः इति कथितं किल, दोषः इति कथनम् अत्र कथम् इदम् उक्तम् इति चेत् परमतानुसारेण उक्तं, तदर्थमेव मया इदानीम् उच्यते। सामान्यतः अन्यसाख्यादिति वदन्ति किल, तद्रीत्या इदं सर्वम् उक्तमस्ति, तदर्थमेव मया उक्तम्। इदम् इयं पङ्क्तिः दृढा स्यात्, तदनुमेव प्रमाणानुपत्तौ उक्तं यद् वक्ष्यते यत् तेन विरोधः न स्यात्। न चेह तथा अहंकारेण संविधि स्वप्रकाशायां, तादृश दोषापादनं संभवति, स्वप्रकाशायां दोषापादनं कथं वक्तुं शक्यते। व्यक्तेस्तु जातेराकारः इति, व्यक्तिः स्वनिष्ठतया एव जातिम् अभिव्यनक्ति इति उक्तं तेन। तत्रापि वदति व्यक्तेस्तु जातिः आकारः, अतः व्यक्तेः जातिः आकारः इति कृत्वा व्यक्तिवृत्तित्वेन जातिः भासते। जातिः न व्यक्त्या अभिव्यज्यते,
व्यक्तेस्तु जातिराकारः इति तदाश्रयतया जाते प्रतीतिः न तु व्यक्ति व्यंग्यत्वात् अतः अंतःकरणभूत अहंकारस्थतया संविदुपलब्धेः वस्तुतः दोषतो वा न किञ्चिदिह कारणमिति न अहंकारस्य ज्ञातृत्वं तथा उपलब्धिर्वा निगमयति अंतःकरणभूतः यः अहंकारः तद्वृत्तित्वेन संविद उपलभ्यते इत्यत्र वास्तविकं वा दोषकृतं वा किञ्चित् कारणं नास्ति इति अहंकारस्य ज्ञातृत्वं वा वस्तुतः अहंकारस्य ज्ञातृत्वेन उपलब्धिर्वा नास्ति तस्मात् स्वत एव ज्ञातृतया सिद्ध्यम् अहमर्थ एव प्रत्यगात्मा ज्ञातृत्वेन स्वत एव सिद्ध्यति इत्युक्तम् स्वत एव इत्यस्य कोऽर्थः इति चेत् अत्र उक्तमस्ति आचार्यैः तत्र अहमर्थो न चेदात्मा प्रत्यक्त्वं नात्मनो भवेदिति श्लोकः अत्र स्मर्तव्यः तस्मात् स्वत एव ज्ञातृतया सिद्ध्यन् अहमर्थ एव प्रत्यगात्मा स्वत एव ज्ञातृत्वेन सिद्ध्यति स्वत एव इति नाम ज्ञातृत्वम् आत्मनः स्वभावः ज्ञोत एव इत्यादिषु उक्तम् तत्र ज्ञातृ अहं जानामि इदमेव भवद्भिः ज्ञातव्यम् अहं जानामि इति प्रतीत्या स्वत एव ज्ञातृत्वेन अहमर्थः सिद्ध्यति अहमर्थस्य ज्ञातृत्वेन सिद्धिः स्वत एव न इतरप्रमाणनिरपेक्षतया अहं जानामि इति प्रतीतिरेव तत्र प्रमाणम् सिद्ध्यन् यः अहमर्थः तर्हि अहमर्थः ज्ञातः इति तस्य आत्मत्वं कथं भवति अहमर्थो न चेद् आत्मा प्रत्यक्तं नात्मनो भवेदिति युक्त्या भवति ज्ञातं वा न ज्ञप्तिमात्रम् अहं भाविवेगमे तु ज्ञप्तेरपि न प्रत्यक्तसिद्धिरित्युक्तम् अहंभावः यदि गच्छति तदानीं ज्ञप्तेः प्रत्यक्तं वक्तुं न शक्यते इति तत्र ज्ञप्तेः स्वयं प्रकाशत्वम् अस्ति चेदपि प्रत्यक्तं न भवति प्रत्यक्तं न भवति यदि अहंभावः गच्छति सुषुप्तिकाले तदानीं ज्ञप्तिः वर्तते प्रत्यक्तं कथं वक्तुं शक्यते प्रत्यक्तं तावत् स्वयं प्रकाशत्वफलित्वं यदि अहमर्थः गच्छति ज्ञप्तिमात्रं भवति ज्ञप्तेः यत् स्वयं प्रकाशत्वं तत्फलित्वं ज्ञप्तेः नास्ति स्वयं प्रकाशत्वं ज्ञप्तेः भवतु तद्गत स्वयं प्रकाशत्वफलभात् ज्ञप्तिः न भवति तमो गुणाभिभावात् परागर्थानुभवाभावाच्च अहमर्थस्य विविक्तस्फुटप्रतिभासाभावेऽपि आप्रबोधात् अहमिति एकाकारेण आत्मनस्फुरणात् सुषुप्तापि नाहंभाव विगमः इति अत्र वदति सुषुप्तिकाले अहमर्थः अनुवर्तते इति भवता उच्यते सिद्धान्तिनः तत् कथम् इति चेत् तत्र वदति तमोगुण अभिभवात् तमोगुणस्य अभिभवः तमोगुणेन अभिभवः अभिभवो नाम ज्ञायते किल अभिभवो नाम अभिभवो नाम सजातीयग्रहणकृतम् अग्रहणम् अभिभवः बलवत् सजातीयसम्बन्धो वा इति उभयमस्ति उभयत्र परिष्कारे परिष्कारद्वये एको परिष्कारः अनेन नोक्तः तमोगुण अभिभवात् तमोगुणेन अभिभवः भवति अभिभवो नाम तारशब्दग्रहणेन यथा वा मन्दशब्दः न गृह्यते तत् तमोगुणस्य आधिक्येन तत्र ज्ञानं न भवति सुषुप्तिकाले परागर्थ अनुभवाभावाच्च किं भवतु तमोगुण अभिभवः कारणम् इत्युच्यते तमोगुण अभिभवः इदानीं भवति तदानीं कश्चित् पदार्थः ज्ञायते किल इति चेत् तत्र परागर्थः अपि नास्ति अत्र
विषय कोऽपि नास्ति परागर्थो नाम इदमर्थः इदमर्थः कोऽपि तत्र नानुभूयते विविक्तस्फुट प्रतिभासः नास्ति चेदपि आप्रबोधाद् अहमिति एकाकारेण आत्मनस्फुरणात् आप्रबोधात् प्रबोधपर्यन्तम् अहमिति आत्मनः एकाकारेण स्फुरणं भवति अतः सुषुप्तापि न अहं भाविगमः सुषुप्तापि अहमर्थः अनुवर्तते तत्र किं भवति अहमर्थः किं करोति सुषुप्तौ अहम् अहम् इति भवति वा अहम् इति शब्दात् तत्र मास्तु प्रत्यक्त्व अनुकूलत्व एकत्वविशिष्टतया तदानीमपि अहमर्थः स्फुरति तर्हि अहमर्थः स्फुरति चेत् सुषुप्तिकाले अहं प्रत्यगस्मि अहम् एकोऽस्मि अहम् अनुकूलोऽस्मि इति ज्ञानं कुतः न भवति चेत् तत् ज्ञानम् धर्मभूतज्ञानम् धर्मभूतज्ञानस्य तु विषयसम्बन्धः नास्ति धर्मभूतज्ञानं यद्यपि अस्ति विषयसम्बन्धाभावात् धर्मभूतज्ञानम् इदानीं न प्रकाशते अहमर्थस्तु प्रकाशते स्वस्मै स्वयमेव प्रकाशते व्यवहारः कुतः न भवति चेत् व्यवहारः सर्वोऽपि धर्मभूतज्ञानप्रयुक्तः इति भवदभिमतायाः अनुभूतेः तथैव प्रथा इति वक्तव्यम् भवदभिमताया अनुभूतिः सापि सुषुप्तिकाले प्रकाशते सुषुप्तिकाले प्रकाशते इत्येव वक्तव्यम् सुषुप्तिकाले प्रकाशते इत्येव वक्तव्यम् इति भवदभिमतायाः अनुभूतेरपि तथैव प्रथा इति वक्तव्यम् तथैव प्रथा नाम कोऽर्थः तत्र तत्र भवदभिमता या अनुभूतिः सापि अस्पष्टतैव तदानीं प्रतीयते इति वक्तव्यं तथैव अस्पष्टतैव प्रथा प्रकाशः इति भवता स्वीकर्तव्यम् इति वदति न हि सुषुप्तोत्थितः कश्चित् अहं भावयुक्त अर्थान्तरप्रत्यनेकाकारात् ज्ञप्तिरहम् अज्ञानसाक्षितया अवतिष्ठे इत्येवं विधां स्वाप समकालाम् अनुभूतिं परामृशति नास्ति अस्माकं मतेपि अस्माकं मते अनुभूति तदानीं विशेषरूपेण प्रकाशते अस्पष्टतया न प्रकाशते इति भवान् यदि वदति तर्हि सुप्तोत्थितपुरुषस्य एतादृशपरामर्शः अपेक्षितः अहम्भाववियुक्त अहम्भावस्तु गतः अर्थान्तरप्रतिनीका आकार अर्थान्तरप्रतिनीकाकारणां भेदरहिता अनुभूतिः ज्ञप्तिः अहम् अज्ञानसाक्षितया अवतिष्ठे अहम् अज्ञानसाक्षित्वेन आसम् सुषुप्तिकाले अज्ञानमस्ति सुषुप्तिकाले अन्तःकरणं नास्ति सुषुप्तिकाले अनुभूतिस्तु अनुवर्तते अनुभूतिः वर्तते अज्ञानमपि वर्तते अज्ञानं तावत् वर्तते इति स्वीकर्तव्यम् अज्ञानं वर्तते इति तत्र किं प्रमाणम् साक्षि अपेक्षितम् असत्यपदार्थानां साक्षिभाष्यत्वं वक्तव्यम् साक्षिभाष्यत्वम् इति न भवति ते पदार्थाः एव न भवन्ति यतः असत्यपदार्थाः ज्ञानसमकालसत्ताकाः असत्यपदार्थाः ज्ञानसमकालसत्ताकाः अज्ञानम् असत्यपदार्थः तस्य तु सर्वदा ज्ञान साक्षिभाष्यत्वं वक्तव्यम् साक्षि किम् अनुभूतिरेव साक्षि अनुभूतिरेव ज्ञप्तिः अज्ञानसाक्षितया ज्ञप्तिः अज्ञानसाक्षी अहं ज्ञप्तिः भूत्वा अज्ञानसाक्षितया अवतिष्ठे अहमिति किमर्थं वक्तव्यम् इदानीम् अहम् अहं विना प्रयोगः इदानीं नास्ति किल सुषुप्तिकाले अहमर्थः गतश्चेदपि इदानीम् अहमर्थः वर्तते किल अहं ज्ञप्तिः अज्ञानसाक्षितया इति पदत्रयमस्ति इदानीम् अहम् इदानीं तत्र परामृशकाले अहम् अपेक्षितम् इदानीं तावत् अहङ्कारणम् अन्तःकरणं वर्तते किल सुप्तोत्थितिकाले अतः अहमपेक्षितम् अज्ञानसाक्षितया ज्ञप्तिः
ज्ञप्तिः अवतिष्ठे अत्र प्रश्नः एवं वक्तव्यं ज्ञप्तिः अज्ञानसाक्षी आसीत् इति अहम् इदानीं जानामि इति वक्तव्यं तथा तेषां पक्षे वक्तुं न शक्यते ते तावत् तादृशज्ञानपरम्परा न स्वीकुर्वन्ति अतः अहम् अज्ञानसाक्षितया तदानीम् आसम् इति तदानीम् अवतिष्ठ इति वर्तमानसामीप्ये लट् प्रयोगः अवातिष्ठ इति प्रयोगः स्यात् अवतिष्ठे इति वर्तमानसामीप्ये प्रयोगः ज्ञप्तिः अहमिति अनुवादः न युक्तः परमते तथात्वाभावादिति आचार्येण पृष्टवती तत्तु टीकायाम् ज्ञायते वा ज्ञप्तिः अहम् इति भवता अनुवादः क्रियते अहम्भाववियुक्त इत्यपि उच्यते एवं परमत अनुवादः सम्यक् न कृतः भगवता इति प्रश्नः तत्र उच्यते प्रत्यगात्मनः प्रकाशाभ्युपगमे अहंत्वेन स्फुरणं दुस्त्यजम् इति सूचनार्थम् प्रत्यगात्मनः प्रकाशः तस्मिन् काले स्वीक्रियते चेत् अहंत्वेन स्फुरणं दुस्त्यजम् इति अभिप्रायः अहंत्वेन स्फुरणं दुस्त्यजम् इति सूचनम् अत्र क्रियते ज्ञातं वा अत एव अहमिति मया तु अन्यथा उक्तम् इदानीं परामर्शकाले अहमिति परामर्शः अपेक्षितः इति परन्तु आचार्यैः एवम् उच्यते अहं प्रत्यगात्मनः परामर्शः क्रियते चेत् अहंत्वेन परामर्शः कर्तव्य एव प्रत्यगात्मनः प्रकाशः अभ्युपगम्यते चेत् अहंत्वेनैव प्रकाशः स्वीकार्यः इति अभिप्रायः इति लिखन्ति अस्तु एवं हि सुक्तोत्थितस्य परामर्शः सुखमहमस्वाप्सम् इति तत्र अनेन प्रत्यवमर्शेन तदानीमपि अहमर्थस्य किं भवति अहं सुखम् अस्वाप्सम् अस्वाप्सम् नाम ज्ञानाभावः तदानीन्तरः ज्ञानाभावः स्वापो नाम ज्ञानाभावः तदानीं किं किं ज्ञायते तदानीम् अहमर्थः आत्मा आसीत् इति ज्ञायते अहं सुखम् अस्वाप्सम् तदानीम् अहमर्थः आसीत् सुखम् इत्यनेन सुखं ज्ञायते अतः सुखित्वम् इति पङ्क्तिरस्ति भाष्ये सुखत्वमिति पङ्क्ति स्यात् तर्हि सुखित्वमिति भगवता किमर्थं भाषितम् इति चेत् तत्र तु आचार्येण श्रुतप्रकाशिकायां तत् तेन प्रत्यक्त्वम् उपपाद्यते इत्युक्तमस्ति तदनन्तरम् अहम् उपवादयामि आत्मनः सुखत्वं ज्ञातृत्वं ज्ञानत्वञ्च अहं सुखम् अस्वाप्सम् अहं सुखम् अस्वाप्सम् इत्यनेन किम् उच्यते तत्र ज्ञातृत्वञ्च ज्ञायते इति अहं सुखम् अस्वाप्सम् इति चेत् पश्यतु ज्ञातृत्वं ज्ञायते इति वक्तुं न शक्यते अहं तदानीं ज्ञानाभाववान् इति परामर्शः भवतः उच्यते अनेन परामर्शेन तदानीं ज्ञातृत्वं लभ्यते इति कथं वक्तुं शक्यते अहं सुखम् अस्वाप्सम् इति परामर्शः अहं सुखं ज्ञानाभाववान् आसम् तर्हि ज्ञानाभावे सुखत्वं भासते किल क्रियाविशेषणानां कर्मत्वं ज्ञानाभावः क्रिया तत्र सुखत्वम् अगायं मधुरं मन्दम् अगामित्येव मधुषु माधुर्यादिवदत्रापि सुखं भाति तदातनम् इति तत्र आचार्याणां वेदान्तदेशिकानां श्लोकः ज्ञायसिद्धाञ्जने अत्रापि चतुर्टीकायां वयं विषयः प्रस्तुतः मन्दं गच्छति गमने मन्दत्वं सुखम् अस्वाप्सम् इत्यत्र स्वापे सुखत्वम् इति स्वापे सुखत्वं कथं भवति ज्ञानाभावे सुखत्वं नाम आत्म अन्तर्भावेण आत्मनः सुखत्वं तर्हि प्रश्नः भवति सुखमहम् अस्वाप्सम् इति किल प्रयोगः भगवता सुखित्वं ज्ञायते इति कथम् उक्तम् इति चेत् तत्र लिख्यते
स्वस्यैव अनुकूलतया स्वेनैव प्रकाशमानत्वे तात्पर्यम् इति। इदं सुखत्वं आत्मनः कस्मै भासते स्वस्मै भासते आत्मा सुखरूपः भवति कस्मै स्वस्मै। तदेव अत्र तत्त्वटीका पंक्तिः नात्र विषयानुभव सुखम् धर्मभूत धी प्रसरत्वं वा विवक्षितम्। ज्ञानशब्देन धर्मभूत धी प्रसरः न विवक्षितः ज्ञातृत्वम् इत्यत्र ज्ञानशब्दः वर्तते किल। सुषुप्तिव्याघात ज्ञातृत्वं मया उक्तं किल सुषुप्तिः वक्तुं न शक्यते। अतः स्वस्य पुंस्त्वादिवत् इति सूत्र विरोधात् पुंस्त्वादिवत् तु अस्य सतः अभिव्यक्तियोगात् इति सूत्रम् अग्रे आगमिष्यति। तत्र अस्ति चेदपि कदाचित् न अभिव्यज्यते इत्युक्तम् तदानीमपि ज्ञानमस्ति इत्युक्तौ तत्सूत्रम् अननुकूलं भवेत्। अतः सूत्रविरोध पूर्वापरभाष्यैः प्रतिक्षिप्तत्वाच्च पूर्वापरभाष्यविरोधः अस्ति। अतः किं कर्तव्यम् इति चेत् अतः स्वस्यैव अनुकूलतया स्वेनैव प्रकाशमानत्वे तात्पर्यम् यद्धि यस्य अनुकूलतया भाति सः तेन सुखीति व्यवह्रियते यस्य येन यद्भाति सः तेन तस्य ज्ञातेति। पश्यन्तु पंक्तिद्वयं कंठस्थी कर्तव्यं यद्धि यस्य अनुकूलतया भाति सः तेन सुखीति व्यवह्रियते। इदानीं न आत्मैव अनुकूलतया भाति अतः आत्मनः अयं सुखीति व्यवह्रियते यस्य येन भाति सः तेन तस्य ज्ञाता इति। अतः आत्मा स्वेनैव यस्य आत्मनः येन आत्मना यद्भाति आत्मा भाति भाति सः तेन ज्ञाता भवति आत्मा स्वयमेव ज्ञाता भवति। अतः ज्ञातृत्वम् इति प्रयोगः सङ्गच्छते न च वाच्यम् इदानीं यथा इदानीं सुखं भवति तथा तदानीम् अस्वाप्सम् इदानीं यथा सुखं भवति तथा तदानीम् अस्वाप्सम् इति प्रतिपत्तिः कर्तुं शक्यते वा इति चेत् अतद्रूपत्वात् प्रतिपत्ते प्रतिपत्तिः तथा नास्ति यथा इदानीं सुखं भवति यथा अहं सुप्तवान् इति नास्ति। सुखमहम् अस्वाप्सम् तदर्थमेव मया उक्तम् अगाधिं मधुरं मन्दम् अगाम् इत्येव मादिषु माधुर्यादिवत् माधुर्यादिवत् अत्रापि सुखं भाति तदातनम् इदानीं यथा सुखं भवति तदा मया स्वापकृतः। अतः सुषुप्तिकाले आत्मा भासते एव आत्मा भासते एव इति न च अहमर्थस्य आत्मनः अस्थिरत्वेन तदानीम् अहमर्थस्य सुखित्वानुसन्धान अनुपत्तिः। पश्यन्तु अहमर्थस्य सुखित्वानुसन्धान इत्यस्ति अहमर्थः आत्मा अस्थिरः अहमर्थः आत्मा अस्थिरः अतः सुषुप्तिकाले अहमर्थस्य सुखित्वं कथम् अनुसन्धातुं शक्यते इति चेत् तत्र यतः सुषुप्तिदशायाः प्रागनुभूतं वस्तु सुप्तोत्थितः मयेदं कृतं मयेदमनुभूतम् अहमयेतद् अवोचमिति परामृशति। एतावत् अस्तु श्वः।